39th दशकं। भवन्तम् अयम् उद्वहन् यदुकुलोद्वहो निस्सरं ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम्। अहो सलिलसञ्जयः स पुनरैन्द्रजालादितो जलौघैव तत्क्षणात् प्रपदमेयताम् आययौ। प्रसुप्तपशुपालिकां निभृतमारुदद्बालिकाम् अपावृतकवाटिकां पशुपवाटिकाम् आविशन् भवन्तमयम् अर्पयन् प्रसवतल्पके तत्पदात् वहन् कपटकन्यकां स्वपुरम् आगतो वेगतः। ततस्त्वत् अनुजारव क्षपित निद्रवेगद्रवत् भटोत्कर निवेदित प्रसववार्तयैवार्तिमान्। विमुक्त चिकरोत्सकरः त्वरितम् आपतन् भोजराट् अतुष्ट इव दृष्टवान् भगिनिकाकरे कन्यकाम्। ध्रुवं कपटशालिनो मधुहरस्य माया भवेत् असौ इति किशोरिकां भगिनिका करालिङ्गितां। द्विपो नलिनीकान्तारादिव मृणालिकाम् अक्षिप अयं त्वत् अनुजामजा उपलपट्टके पिष्टवान्। ततो भवत् उपासको झटिति मृत्युपाशादिव प्रमुच्य तरसा एव सा समधिरूढरूपान्तरा। अधस्तलम् अजग्मुषि विकसत् अष्टबाहुस्फुरा महायुधमहोगताखिल विहाय सादिद्युते। नृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवत् अन्तकः क्वचन चिन्त्यतां ते हितम् इति त्वदनुजा विभो खलम् उदीर्यतं जग्मुषि मरुद्गणपणायिता भुवि च मन्दिराण्येयुषि। प्रगे पुनरगात्मजां वचनमेरिता भूभुजा प्रलम्बबकपूतना प्रमुखदानवामानिनः। भवन्निधनकाम्यया जगति बभ्रमुः निर्भयाः कुमारकविमारकाः किमिव दुष्करं निष्कृपैः। ततः पशुपमन्दिरे त्वयि मुकुन्द नन्दप्रिया प्रसूति शयने शये रुवति किञ्चिदञ्चत्पदे। विबुध्य वनिता जनैः तनयसम्भवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम्। अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथमम् आपिबन्त्यादृशा पुनः स्तनभरं निजं सपदि पाययन्त्या मुदा मनोहर तनुस्पृशा जगति पुण्यवन्तो जिताः। भवत् कुशलकाम्यया सकलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किं नाददात्। तथैव पशुपालकाः किमु न मङ्गलं ते निरे जगत्त्रितयमङ्गलत्वमिह पाहि माम् आमयात्। 40th Dashakam. तदनुनन्दममन्तशुभास्पदं नृपपुरीं करदानकृते गतं समवलोक्य जगाद भवत्पिता विदितकंससहाय जनोद्यमः। आयि सखे तव बालकजन्म मां सुखयते अद्य निजात्मजन्मवत् इति भवत्पितृतां व्रजनायके समधिरोप्य शशंस तमादरात्। इह च सन्त्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायको भवत् अपायभिया द्रुतं माययौ। अवसरे खलु तत्र च काचन व्रजपते मधुराकृतिरङ्गना तरलषट्पद लालितकुन्तला कपटपोतकते निकटं गता। सपदि सा कृतबालकचेतनाः निशिचराल्वयजाखिलपूतना व्रजवधूष्विह केयमिति क्षणं विमृशतीषु भवन्तम् उपाददे। ललितभावविलासकृतात्मभिः युवतिभिः प्रतिरोधम् अपाहृता स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने। समधिरुह्य त्वदङ्गम् अशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुशमण्डलं प्रतिशुशूषित दुर्विषदूषितम्। असुभिरेव समं धयति त्वयि स्तनमसौ स्तनितोपमनिस्वना निरपदद् भयदायि निजं वपुः प्रतिगता प्रविसार्य भुजाउभौ। भयदघोषणभीषणविग्रह श्रवणदर्शन मोहितवल्लवे व्रजपदे तदुरहास्थलखेलनं ननु भवन्तमगृह्णत गोपिकाः। भुवनमङ्गलनामभिरेव ते युवतिभिः बहुधा कृतरक्षणः त्वमयि वातनिकेतननाथ माम् अगदयन् कुरु तावकसेवकम्।